श्री गुरुभ्यो नमः। हरिः ॐ मा सहस्रशिरेखापुरुषः सहस्राक्षः सहस्रपात सभूमिगुं सर्वतस्पृत्वात्यतिष्ठद्दशाङ्गुलं मा पुरुख एवेदघुं सर्वं यदभूतं यच्च भाव्यं मा भूतामृतत्वस्येषानो जदन्नेनातिरोहति एतावानस्य महिमा तु जायांश्च पुरुखः पादोस्य विश्वाभूतानि त्रिपादस्यामृतं दिवे त्रिपादूर्ध्व उदयत्पुरुखः पादोस्येहा भवत्पुनः ततो भिक्वं व्यक्रामत्साशनानशने अभि ततो विराड जायत विराजो अधिपुरुखः स जातो अत्यरिच्य तपश्चाद्भूमिमथो पुरः तस्माद्यज्ञात् सर्वभूतः संभृतं प्रेखदाज्यं मा पशुस्तांश्चक्रे वा यज्ञ नारण्य घ्रम्याश्च जे तस्माद्यज्ञात् सर्वभूतरेचः सामानि जघिरे छन्दागुंसि जघिरे तस्माद्यजुस्तस्मादजायत तस्मादश्वा अजायन्त जे केचो भयादतः गावो ह जघिरे तस्माद्जाता अजावयः तं यज्ञं बरहिखि प्रोक्षन् पुरुखं जातमग्रतः तेन देवा अयजन्त साध्या रेखयश्च जे यत्पुरुखं व्यदधुः कतिधाभ्यकल्पयन् मुखं किमस्यासित् किं बाहु किमूरु पादा उच्येते ब्रह्मणोऽस्य मुखमासीत् बाहुराजन्यः कृतः ऊरु तदस्य जद्वैश्यः पद्भ्यागुशूद्रो अजायत चन्द्रमा मनसो जातश्चक्षुः सूर्यो अजायत श्रोत्राद्वायुश्च प्राणश्च मुखादग्निरजायत नाभ्या आसीदन्तरिक्षघ्नौ शीर्ष्णौ द्यौः समवर्तत पद्भ्यां भूमिर्दिशः श्रोत्रात्तथा लोकान् अकल्पयन् यत्पुरुखेण हविखा देवा यज्ञमतन्वत वसन्तोऽस्यासीदज्यं ग्रीक्म इद्मः शरद्ध।